हरिः ओम्। ओम श्री गुरुभ्यो नमः। नमः सर्वेभ्यः। सर्वेषां हार्दं स्वागतम्। प्रार्थनया कक्षाम् आरम्भं कुर्मः। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम् परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। गुरुरेव गतेर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो ज्ञानं देहि स्मृतिं देहि विद्यां देहि सरस्वती प्रतिष्ठां कवितां देहि शक्तिं शिष्य प्रबोधिकाम् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। धन्यवादः। इदानीं श्लोकद्वयम् अत्र तिष्ठति। अद्य तद् श्लोकं पश्यामः। अत्र अत्र एतत् श्लोकमस्ति विष्णुप्रार्थना श्लोकम् एतद् महाभारतस्य अनुशासनिकपर्वतः विष्णुसहस्रनामस्य ध्यानश्लोकस्य अन्तर्गतः एतद् श्लोकः व्यासमुनिः विरचितः श्लोकः अयं विष्णुसहस्रमन्त्रम् अपि अस्ति एतद् एकं पारमार्थिकम् आनन्दं ददाति तस्य चञ्चलं मनः शान्तं करिष्यति तथा च सः स्थायी आनन्दं प्राप्स्यति येन सः स्वस्थः सुखी च भविष्यति इति अत्र आदौ श्लोकं पठामि। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। अत्र पदच्छेदः एवं भवति। शान्तः आकारं भुजगः शयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिः ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोक एकनाथम्। अत्र भ महाप्राण अत्र अनुस्वारानन्तर गकार अस्ति। ग कवर्गस्य द्वितीय वर्णः, अतः तस्य पञ्चमवर्णः ञकारः, अतः ञकार अत्र अनुनासिकवर्णम् अत्र परसवर्ण इति उच्यते, तद् वक्तव्यम् इति अत्र महाप्राणम्। अत्रापि प्रथमवर्णककारस्य अत्र ञकार वक्तव्यम्। अनुस्वारानन्तर ककार अस्ति, अतः ञकार वक्तव्यम्। अत्रापि अत्र यकार तद् पूर्वे अहम् उक्तवती किल, यावल इति तस्य परसवर्णः
याल् वाल अनुनासिक यावाल एव अस्ति, अतः यकारस्य परसवर्ण अनुनासिका अनुस्वारानन्तरं यकार अस्ति, अतः यकारस्य परसवर्णः यकार एव, तद् वक्तव्यं। नैयोगि एवं वक्तव्यं। भिर्ध्य अत्रापि महाप्राणम् अस्ति, भा भा महाप्राणं, थ महाप्राणम्। अस्तु, इदानीम् अन्वयं वदामः। अत्र वन्दे इति अहं वन्दे, अहं विष्णुं वन्दे इति। अत्र सर्वाणि तस्य विशेषणपदानि सन्ति। अत्र अहं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिः। अत्र योगिभिः अत्र रेपः आगच्छति, रेपस्य विसर्गस्य रेपः भवति अत्र, अतः योगिभिर्ध्यानगम्यं भवभयहरं सर्वलोकैकनाथं विष्णुम् अहं वन्दे इति भवति अत्र। अनन्तरम् अत्र शान्ताकारः इत्युक्ते, शान्ताकारम् इत्युक्ते शान्तः आकारः इति अत्र वक्तुं शक्यते। भुजगः शयनं, भुजगः इत्युक्ते अत्र सर्पः इति वदामः, अत्र सर्पः इति विष्णु शयनस्य कृते तस्य सर्पस्य उपरि एव सः शयति खलु, अतः शयनं करोति, अतः सर्पः अत्र भुजगः। अनन्तरं भुजगः किमर्थम् इत्युक्ते तस्य नाम इति वदामि चेत् तत्र वक्रगतेन सः गच्छति, भुजगः सर्पः वक्रगतेन गच्छति, वक्रमार्गेण गच्छति इति कारणेन सर्पस्य अपरनामः भुजगः इति। अत्र पद्मनाभं, पद्मं नाभौ यस्य सः, तस्य नाभौ पद्मः अस्ति, अतः पद्मनाभ इति नाम। अनन्तरं सुरेशं, सुराणाम् ईशः इति, अत्र सुर देवतानाम् ईशः। विश्वाधारम्, अत्र विश्वस्य आधारः विष्णुः एव इति। गगनसदृशं, गगनेन सदृशः इति। अत्र मेघवर्णं, विष्णु देवस्य वर्णः किम् अस्ति इत्युक्ते मेघः, मेघः इव तस्य वर्णः अस्ति। नीलवर्णः खलु, कृष्णवर्ण नीलवर्ण इति वदति किल, तदेव वर्णः मेघवर्णः। शुभांगं, शुभानि अङ्गानि, शुभानि इत्युक्ते सुन्दराणि अङ्गानि, सः यस्य सा इति विष्णुः अत्र विशेषणं। लक्ष्मीकान्तं, लक्ष्म्याः कान्ता, लक्ष्म्याः पतिः विष्णुः खलु, अतः लक्ष्मीकान्तं। कमलनयनं, तस्य नयनं कमलः इव अस्ति, अतः कमलनयनं। योगिभिः, ऋषिभिः, योगिनः, अत्र ध्याने अत्र ध्याने ये अस्ति तं ध्यानेन तं प्राप्नुवन्ति इति अर्थः योगिभिः। अत्र भवभयहरं, भवस्य भयं भवभयहरं, तद् हरति, भवभयं हरति इति। अत्र यन्मनः भयं नाशयति इति अर्थ। अत्र सर्वलोकैकनाथम्, अत्र सर्वेषां लोकानाम् एकः नाथः इति अर्थ, सर्वलोकाः इति अर्थ, एकः नाथः एकनाथः इति। अनन्तरं सर्वलोकैकनाथम्, अत्र सर्वलोकानाम् एकैकनाथः तम्, एतद् सर्वाणि अपि विष्णु इति पदस्य विशेषणं भवति अत्र। अस्तु, इदानीं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। एकवारम् अर्थं वदामि, किञ्चित् एव अस्ति अत्र। सर्वलोकैकस्वामी विष्णु अहं नमामि इति। अत्र सः शान्तमूर्तिः अस्ति, सः आदिशेष उपरि शयितवान्, तस्य नाभ्यां पद्मः धरति अस्ति। देवतानां स्वामिः सः, विश्वाधारः, गगनसदृशः, मङ्गलाङ्गः, नीलमेघश्यामः, कमलाक्षः सः, कमलापतिः सः, संसाराभयनाशकः, निवारकः सः, योगिनां ध्याने एव गोचराः भवति, तस्मै नमामि इति एतद् श्लोकस्य अर्थम् अस्ति। इदानीं पावना धनशेखर भगिनी।
शान्ताकारं पावना धनशेखर भगिनी देविका राजसिंगम भगिनी राम राम। शान्ताकारं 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 भुजगशयनं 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 पद्मनाभं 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 सुरेशं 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 विश्वाधारं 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 गगनसदृशं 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 मेघवर्णं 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 शुभाङ्गं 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 लक्ष्मीकान्तं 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 कमलनयनं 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 योगिभिः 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 ध्यानगम्यं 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 वन्दे विष्णुं वन्दे विष्णुं वन्दे विष्णुं भवभयहरं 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 सर्वलोकैक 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 नाथं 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 शान्ताकारं भुजगशयनं शान्ताकारं भुजगशयनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं पद्मनाभं सुरेशं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं विश्वाधारं गगनसदृशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं मेघवर्णं शुभाङ्गं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं लक्ष्मीकान्तं कमलनयनं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं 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 वन्दे विष्णुं वन्दे विष्णुं वन्दे विष्णुं भवभयहरं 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 सर्वलोकैकनाथं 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 शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्
लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यम् लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यम् लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् लक्ष्मीकान्तं कमलनयन योगिभिर्ध्यानगम्यम् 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 वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् फुल् श्लोक लक्ष्मीकान्तं फुल् श्लोक कमलनयनै वदतु भगिनि शान्ताकारम् अत्र शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् सम्यक् सुजाता केआर भगिनी। शान्ताकारं न भुजगशयनं न न न भगिनि कारङ्ग् आगच्छति चेत् किम् आगच्छति अत्र ककार खलु अत्र भकार अस्ति पाप बा भा मा खलु स तो अत्र स अनुस्वारस्य अनन्तरं भकार अस्ति चेत् मकार आगच्छति कारङ्ग् न कारम् मकार एव शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं
विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। अरुणादया भगिनी शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं पद्मनाभ नास्ति पा पद्मनाभ पद्मनाभ पाप पि पद्मनाभ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् कैक लोक कैक लोकैक लोक एक लोकैक सर्वलोकैकनाथम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगन विश्वा शंकरश विश्वाधार विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं शुभा शु शंकरश मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। अत्र नयनै इति उक्त्वा मा स्थगयतु कंटिन्यूस् अत्र ओके नयनै योगिभिर्ध्या इति नयनै योगिभिर्ध्या न ओके ओके लक्ष्मीकान्तं कमलनयनै योगी एवं न कमलनयनै योगिभिर्ध्या इति कमलनयनै योगिभिर्ध्यानगम्यं योगिभिर्ध्यानगम्यम् सौम्या भगिनी शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगिभृध्यानगम्यं भ्रू न भगिनि योगिभिर्ध्यानगम्यं योगिभिः ध्यान योगिभिर्ध्यानं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। एकवारं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। अत्र अहं पूर्वे उक्तवती खलु नयनै इति उक्त्वा अत्र मा स्थगयतु कंटिन्यूस् अस्ति अत्र नयनै योगी इति कंटिन्यूस् ओके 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 एम मंजुला भगिनी एम मंजुला भगिनी शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं
विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कनयनयोगिनगम्यं Once again, Lakshmi, लक्ष्मीकान्तं कमलनय Kamalanai nasti. योगिभृद्यानगम्यं Kamalanayana. Hello, Nayana. लक्ष्मीकान्तं कमलनयोगिभृद्यानगम्यं Kamalanayanai. कमलनयनै Bru योगिभृद्यानगम्यं nasti. Yogi bhirdhyana. Na na na. योगिभृद्यानगम्यं योगिभृद्यानगम्यं Bri nasti bagini. Bri asti matra. Kevala B kalu. ओके ब्रि Bri ब्रि na. ब्रि भिर् ध्यान ओके भिर् इत्युक्ते रेप अस्ति किल अत्र विसर्ग भवति योगिभिः विसर्गस्य रेपः इति वक्तव्यम् अत्र सो अत्र भिर्ध्यान भिर् इति वक्तव्यम् ओके ओके योगिभृद्यानगम्यं ओके प्राक्टिस् करोतु ओके वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयोगिभृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् एतत् पठतु भगिनि One more. एक लैन् एव One लक्ष्मीकान्तं लक्ष्मीकान्तं कमलनयनै योगी कमलनै इत्युक्ते किं भवति न खलु लक्ष्मीकान्तं कमलनयनै लक्ष्मीकान्तं कमलनयनै योगी कान्तं वदतु कान्तं अनुस्वार रूल्स् अस्ति अत्र लक्ष्मीकान्तं कमलनयनै योगिभृद्यानगम्यं बृद्यानगम्यं I should say ब्री नास्ति भगिनि बिर् Okay. प्राक्टिस् करोतु प्राक्टिस् सेशन् बृद्यानगम्यम् ओके अस्तु नेक्स्ट् श्लोकं यं ब्रह्मा वरुणेन्द्र यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः अत्र महाप्राणम् अस्ति अत्र पूर्वतनश्लोके अस्ति किल तदेव अत्र यै योगिनः अत्र अनुस्वारानन्तरं नकार अस्ति तवर्गस्य अन्तिमवर्ण परसवर्ण भवति अतः नकार तन्न इति वक्तव्यम् अन्य किमपि नास्ति अत्र ओके इदानीं पदच्छेदः कुर्मः यं ब्रह्मा वरुणः इन्द्रः रुद्रः मरुतः स्तुन्वन्ति दिव्यैः स्तवैः वेदैः स अंग
पदक्रम उपनिषदैः गायन्ति यं सामगाः ध्यान अवस्थित तद्गतेन मनसा पश्यन्ति यं योगिनः यस्य अन्तं न विदुः सुर असुर गणाः देवाय तस्मै नमः इति भवति। अन्वयम् एवम् अस्ति, देवाय तस्मै नमः इति। यं ब्रह्मा वरुण यं ब्रह्मा वरुण इन्द्र रुद्र मरुतः दिव्यैः स्तवैः स्तुन्वन्ति यं सामगाः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं योगिनः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यस्यान्तं सुरासुरगणाः न विदुः। अत्र ब्रह्म इति पृथक् पदमस्ति, अन्यत् किञ्चित् समस्या अत्र वर्तते, तद् इदानीं मास्तु। अन्यत् अस्ति अत्र स्तवैः इत्युक्ते स्तोत्रैः, स्तोत्रः इति अत्र श्लोकः इति वक्तुं शक्यते। अत्र श्लोकैः श्लोकः इति अत्र दिव्यैः स्तोत्रैः एते देवाः तं स्तुन्वन्ति इति अर्थमस्ति। पुनः अत्र वेदैः तथा साङ्गपदक्रमोपनिषदैः सामगाः तं गायन्ति इति। अत्र साङ्गपदक्रमोपनिषदैः अत्र साङ्गेन पदेन क्रमेण इति भवति। उपनिषद्भिः सह देवः स्तूयते इति सामगैः इति अर्थं भवति अत्र। अत्र पुनः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनः इति अत्र। अनन्तरं ध्याने स्थितः मनं ध्यानस्थितमनाः इति अर्थं। तद्गतं येन तद्गतं मनः इति अत्र भवति। अत्र ध्यानावस्थितमनः नाम ध्याने स्थितः मनः इति, ध्याने एव मग्नमस्ति तदेव अत्र सः तद् मनः इति तदर्थः भवति अत्र। अनन्तरं पुनः अत्र तद्गतः मन इत्युक्ते अत्र तद्नाम इति अस्ति ब्रह्मदेवः इति अत्र अर्थं वक्तुं शक्यते, तदेव भवति अत्र। तद् चिन्तनेन इत्युक्ते मनः सर्वम् अपि देव एव अस्ति इति, ध्यानेन अवस्थितः अस्ति इति अर्थ। तादृशेन मनसा योगिनः तं देवं पश्यति इति अर्थम् अत्र अस्ति। अनन्तरं योगिनः स्वाध्यानफलात् पुनः तद्गतमनसा च तं देवं पश्यति इति अर्थः। अत्र पुनः सुरासुरगणाः अत्र अस्ति किल, सुरासुरगणाः, सुरः असुराः तेषां गणाः इति अत्र। ते गणाः न विदुः न जानन्ति इति अत्र। यस्य अन्तं न जानन्ति इति, किं न जानन्ति इति वदति चेत् अत्र अन्तं न जानन्ति। सुरा असुरगणाः देवाय तस्मै नमः, अहं देवं नमामि इति अत्र अर्थः भवति। अत्र एतेन श्लोकेन गीतामाहात्म्यं श्लोकः इति समाप्यते। अत्र एतैः श्लोकाः गीताशास्त्रम् इदं पुण्यम् इति अस्ति किल, तदारभ्य सर्वोपनिषदो गावः इति पर्यन्तम् अत्र गीतामाहात्म्यम् एव वर्तते। अनन्तरम् अन्ये श्लोकाः ध्यानश्लोकाः इति वक्तुं शक्यते। एवं वस्तुतः अत्र सम्प्रदायं भवति यत् वयं गीतापठनं करोति चेत् कुर्मः अत्र तत्समये एव सर्वदा ध्यानश्लोकानां प्रथमं पारायणं कुर्मः इति। प्रथमं गीताध्यानं पारायणं कृत्वा गीतामाहात्म्यम् अपि सर्वे श्लोकानां पारायणम् अत्र क्रियते इति सम्प्रदायः अत्र अस्ति। इदानीं श्लोकं प्रति गच्छामः। अत्र यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः।
श्वेता नायक भगिनी हरि ओम् यं ब्रह्मा एकवारं यं ब्रह्मा वरुणः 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 इन्द्रः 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 रुद्रः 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 मरुतः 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 स्तुन्वन्ति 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 दिव्यैः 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 स्तवैः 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 वेदैः वेदैः एकवारं वेदैः साङ्ग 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 पदक्रम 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 उपनिषदैः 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 गायन्ति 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 यं सामगाः यं सामगाः यं सामगाः ध्यान अवस्थित ध्याना अवस्थिता ध्याना अवस्थिता तद्गतेन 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 मनसा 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 पश्यन्ति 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 यं योगिनः यं योगिनः यं योगिनः यस्य अन्तं यस्य अन्तं यस्य अन्तं न विदुः न विदुः न विदुः सुरासुर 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 गणाः गणाः देवाय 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 तस्मै नमः तस्मै नमः तस्मै नमः यं ब्रह्मा यं ब्रह्मा यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः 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 स्तुन्वन्ति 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 दिव्यैस्तवैः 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 अत्र विसर्ग अस्ति विसर्गस्य सकार इति दिव्यैस्तवैः इति वक्तव्यं दिव्यैस्तवैः सम्यक् दिव्यैस्तवैः अत्रापि विसर्गस्य सकार वेदैः साङ्गपदक्रमोपनिषदैः वेदैः साङ्गपदक्रमोपनिषदैः सम्यक् वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति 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 यं सामगाः यं सामगाः यं सामगाः ध्यानावस्थित ध्यानावस्थिता ध्यानावस्थिता तद्गतेन मनसा तद्गतेन मनसा पश्यन्ति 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 यं योगिनः यं योगिनः यं योगिनः यस्यान्तन्न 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 अत्रापि विसर्गस्य सकार विदुःसुरासुरगणाः सुरगणाः विदुःसुरासुरगणाः
देवाय तस्मै नमः देवाय तस्मै नमः देवाय तस्मै नमः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः स्तुन्वन्ति दिव्यैस्तवैः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः वेदैः साङ्गपदक्रमोपनिषदैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः गायन्ति यं सामगाः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा ध्यानावस्थिततद्गतेन मनसा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः पश्यन्ति यै योगिनः पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः यस्यान्तन्न विदुः सुरासुरगणाः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः देवाय तस्मै नमः देवाय तस्मै नमः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः
यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्त्यानन्त विदुःसुरा यस्यान्तन्न विदुःसुरासुरगणाः देवाय तस्मै नमः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तन्न विदुःसुरासुरगणाः देवाय तस्मै नमः। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तन्न विदुःसुरासुरगणाः देवाय तस्मै नमः। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तन्न विदुःसुरासुरगणाः देवाय तस्मै नमः। इति गीताध्यानं सम्पूर्णम्। भगिनी ओके भगिनी इति गीताध्यानं सम्पूर्णम्। इति गीताध्यानं सम्पूर्णम्। अस्तु उमा पाटिल भगिनी नमस्ते भगिनी। फुल श्लोक। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तन् भगिनी यै योगिनः पश्यन्ति यै योगिनः यस्यान्तन्न विदुःसुरासुरगणाः देवाय तस्मै नमः। धन्यवाद भगिनी। सरसिजा सुरेश भगिनी यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः दीर्घमस्ति सामगाः
ध्यानवस्थित ध्याना दीर्घम ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यः योगिनः यफ्ना यै पश्यन्ति ये योगिनः यै योगिनः पश्यन्ति ये योगिनः यस्यान्तन् न विदुः सुरासुरगण विदुस् सुरासुरगणाः देवाय तस्मै नमः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति ये योगिनः यस्यान्तन् न विदुस् सुरासुरगणाः गणाः सुरासुरागणाः सुरगण सुरा असुरा सुरासुरा इति सुरासुरगणाः देवाय तस्मै नमः अनुराधा संपत् भगिनी यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः सुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः सुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः सम्यक् उषा सुन्दरं भगिनी यं ब्रह्मा वरुणेन्द्र रुद्रमरुदः सुन्वन्ति दिव्यैस्तवैः देवैः शङ्खपदक्रमोपनिषदैः वेदैः नास्ति भगिनि देवैः शाङ्कापद वेदैः ओके वेदैः शाङ्कापदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः यं ब्रह्मा वरुणेन्द्र रुद्रमरुदः सुन्वन्ति दिव्यैस्तवैः वेदैः शङ्खपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा नास्ति गतेन तकार तद्गतेन ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः एकम् आवतु यं ब्रह्मा
यशा भगिनी स्टाप शोभाराणी भगिनी देवर शोभाराणी भगिनी यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः सम्यक् one more devotee भगिनी can we call one more devotee one more इंद्रा नारायणन भगिनी यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः एकवारम् यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः इति गीताध्यानं सम्पूर्णम् इति गीताध्यानं सम्पूर्णम् इति गीताध्यानं सम्पूर्णम् सम्पूर्णम् ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ गीताध्यानम् ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम् नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्रा येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम् भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी
कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जनषट्पदैरहरहः पेपेयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसि न श्रेयसे मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहौ वन्दे परमानन्दमाधवम् गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोः पदमवाप्नोति भयशोकादिवर्जितः गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च मलनिर्मोचनं पुंसां जलस्नानन्दिने दिने सकृद्गीताम्भसि स्नानं संसारमलनाशनम् गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता भारतामृतसर्वस्वं विष्णोर्वक्त्राद्विनिसृतं गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावः दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुः सुरासुरगणाः देवाय तस्मै नमः इति गीताध्यानं सम्पूर्णम् मङ्गलाचरणं वदामि यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी लोकोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः
स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु। धन्यवादः।